नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। सर्वोच्चन्यायालयस्य आगामिनि प्रधानन्यायाधीशस्थाने न्यायाधीशस्य सूर्यकान्त महोदयस्य नाम मुख्यन्यायाधीशः श्री बी.आर. गोगोई महाशयः निरदिशत्। एतदर्थं स्वयं केन्द्रसर्वकारं प्रति लेखं प्रेषितवान्। मुख्यन्यायाधीशस्य सेवनविरामकालः नवंबर मासस्य 23 दिने समागते सति एषः निर्देशः सः अदात्। केन्द्रनियममन्त्रालयः एतद् विषये अस्य निर्देशं पृष्टवान् आसीत्। गवाई महोदयात् परं वरिष्ठतासूचिकायां द्वितीयस्थानीयः भवति श्री सूर्यकान्त महोदयः। यदि न्यायाधीश निगमनविज्ञापनं राष्ट्रपतिः निवेदयति तर्हि सर्वोच्चन्यायालयस्य 53तम मुख्यन्यायाधीशः भविष्यति श्री सूर्यकान्त महोदयः। केरला इन्फ्रास्ट्रक्चर इन्वेस्टमेंट निक्षेप संघस्य किफ्बी इति धनकार्य संघस्य रजत जयन्ती समारोहः बृहद्रूपेण अनन्तपुरी निशागन्धी वेदिकायां नवंबर मासस्य 4 दिने मुख्यमंत्री श्री पिणराई विजयन महोदयः उद्घाटनं करिष्यति। किफ्बी संघस्य उपलब्धि प्रतिपादिक स्मरणिका अस्मिन् समये एव सः प्रकाशयति। धनमंत्री श्री के.एन. बालगोपाल महोदयः अध्यक्षपदवीम् अलङ्करिष्यति। इतरमन्त्रिणः विधानसभा सामाजिकाः जननेतारश्च भागभाजः भवेयुः। 1920-द्विसहस्रतमवर्षस्य नवंबर मासस्य 11 दिने आविष्कृता किफ्बी धनकार्यपद्धतिः 16-द्विसहस्रतमवर्षात् आरभ्य पश्चात्तलविकसनमेखलायां सक्रियरूपेण प्रवर्तनम् आरभत च। धन्यवादः।